वासुदेवाय। नारायण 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 नारायण। ओम श्री गुरुवायूरप्पा शरणं। श्री हरे नमः। स्वामिये शरणमय्यप्पा। अगजानन पद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तम् उपास्महे। श्रीमहागणपतये नमः। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। श्रीहयग्रीवमूर्तये नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। श्रीमहासरस्वत्यै नमः। पीताम्बरकरविराजितशङ्खचक्र कौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशं हृदि भावयामि। श्री कृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव। श्री कृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव। श्री कृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव। मोक्षाब्धिसारम्य भागवताख्यदद्नोः नारायणीय नवनीतमहो गृहीत्वा मायामयौघपरितप्तजनाय योगात् नारायणाय अवनिसुराय नमोऽस्तु तस्मै। न भोग्यवस्तूनि न नाकपृष्ठं न सिद्धिलाभं परमीशकाङ्क्षे प्रसन्नमन्दस्मितसुन्दरं ते मुखाम्बुलं दर्शय सन्ततं मे। ॐ श्री हरये नमः। फोर्थ दशकं। फिफ्थ वन। How many of you are there today? 1, 2, 3, 4, 5, 6, 7. 1 to 5. Somebody, okay. Anita ji, fourth dashakam, the first shloka you read. Ma'am, could you please excuse me? I'm not very familiar with the tune, ma'am, this time. I'll tell you that. कल्यतां मम कुरुष्व तावतीं कल्यते भवदुपासनं यया स्पष्टमष्टविधयोगचर्यया पुष्टया तव तुष्टिमाप्नुयाम्। Can you say? कल्यतां मम कुरुष्व तावतीं कल्यते भवदुपासनं यया स्पष्टमष्टविधयोगचर्यया पुष्टया तव तुष्टिमाप्नुयाम्। Very nice. Next. ब्रह्मचर्य दृढता। Somebody else can say. Wait, second one. Kamala ji, you can say. Yes, ma'am. ब्रह्मचर्य दृढतादिभिर्यमै राप्लवादिनियमैश्च पाविताः कुर्महे दृढममीतु कासनं पङ्कजाद्यमपि वा भवत्पराः। Next. Purna Chandra ji, third one. Yes, ma'am. सारमन्तरनुचिन्त्य सन्ततं प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषयागता इन्द्रियाणि विषयागता यास्महे भवदु
Upasanonmukha. There is no a here, no ma'am. Where, ma? Vishayadata prahutyasmahe bhavadupa. Yasmahe. Yes, Yasmahe only. It is no, there is no a here. That A is included only. It is Yasmahe, yasmahe bhavadupasanon mukhaha, mukhaha. Mukhaha. Okay, very Shall I nice. read it again, ma'am? Yeah, one more time. तारमन्तरनुचिन्त्य सन्ततं प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषयादता प्रहृत्यास्महे भवदुपासनोन्मुखाः. Next. Who is there? Saraswati ji. Yes, ma'am. अस्फुटे वपुषिते प्रयत्नतो धारये मदिशनां मुहुर्मुहुः तेन भक्तिरसमन्तरार्थताम् उद्वहेम भवदग्रिचिन्तकाः भवदङ्घ्रिचिन्तकाः. Very nice. Next, Deepti ji. विस्फुटावयवभेदसुन्दरं त्वद्वपुः अश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्त्वदाश्रयाः. Very nice. Okay. So today we will do the 6th one. Lakshmi ji, you can repeat. Lakshmi ji, you're there? Yes, ma'am. Yes, ma'am. You repeat the 6th one. Yes, Okay? yes, ma'am. Yes, ma'am. ध्यायतां सकलमूर्तिमीदृशीं ध्यायतां सकलमूर्तिमीदृशां दृशीं दृशि ई मूर्ति मूर्तिमीदृशीं. in Tamil drisham. Drishim, drishim, like this, like that. First starting dhyaya. Dhyayatam sakala murtim idrishim. So dhyayatam sakala murtim idrishim. Okay. Dhyayatam sakala murtimidrishim. Dhyayatam sakala murtimidrishim. Unmishan madhurata hritatmanam. Unmisan mathurada hritatmanam. Everybody put those, some mark so that you understand where you need to break. Okay. Unmishan madhurata hritatmanam. So unmishan madhurata hritatmanam. Okay. Say now. Unmisan madhurada hritatmanam. Unmisan madhurada hritatmanam. Madhurata hritatmanam. Unmisan madhurata hritatmanam. Very nice. Unmisan madhurata hritatmanam. Yes, ma'am. Sandramodarasarupamantaram. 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 Brahmarupamaiteva bhasate. Brahmarupamayi deva bhasate. Very nice.
ब्रह्मरूपमयि देव भाषते ध्यायतां सकलमूर्तिमीदृशीम् उन्मिषन्मधुरता हृतात्मनाम् ध्यायतां सकलमूर्तिमीदृशीम् उन्मिषन्मधुरता हृदात्मनाम् ध्यायतां सकलमूर्तिमीदृशीम् उन्मिषन्मधुरता हृदात्मनाम् सान्द्रमोदरसरूपमान्तरम् ब्रह्मरूपमयितेव भासते सान्द्रमोदरसरूपमान्तरम् ब्रह्मरूपमयि देव भाषते Here you have to be careful. It is not deva bhasate. It is ta. Ta. Te va Teva. bhasate. Okay. Te ava bhasate. So te. Okay. So here again Sandra Modarasa Rupa Mantaram. Don't say the. Mantaram. Mantaram. Then San- Brahma Rupamai Teva Bhasate. Teva. Teva. T. सान्द्रमोदरसरूपमान्तरम् ब्रह्मरूपमयि देव भाषते Very nice, very nice. Now both the lines together. ध्यायतां सकलमूर्तिमीदृशीम् उन्मिषन्मधुरता हृतात्मनाम् सान्द्रमोदरसरूपमान्तरम् ब्रह्मरूपमयि देव भाषते Very nice. Next, Anita ji, can you tell this? ध्यायतां सकलमूर्तिमीदृशीम् उन्मिषन्मधुरता हृतात्मनाम् सान्द्रमोदरसरूपमान्तरम् ब्रह्मरूपमयितेव भासते Very nice. Next, Kamala ji, Yes, ma'am. seventh one, okay. तत्समास्वदनरूपिणीं स्थितिं तत्समास्वदनरूपिणीं स्थितिम् If in any of the books it is written as Swadana, then cut off that A, okay? It is Swadana, okay? तत्समास्वदनरूपिणीं स्थितिं तत्समास्वदनरूपिणीं स्थितिम् तत्समास्वदनरूपिणीं स्थितिम् स्थितिं स्थितिम् ति illa okay. is ith so sthitim स्थितिम् स्थितिम् okay got it तत्समास्वदनरूपिणीं स्थितिम् त्वत्समाधिमयि विश्वनायक त्वत्समाधिमयि विश्वनायक त्वत्समाधिमयि विश्वनायक very nice आश्रिताः पुनरतः परिच्युतौ आश्रिताः पुनरतः परिच्युतौ आश्रिताः पुनरतः परिच्युतौ आरभे महि च धारणादिकम् वारभे because we have put tyau it is already done okay आरभे महि च धारणादिकम् आरभे महि च धारणादिकम् first line तत्समास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक
तत्समास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक Very nice. तत्समास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक Very nice. आश्रिताः पुनरतः परिच्युतौ आरभे महि च धारणाधिकम्. आश्रिताः पुनरतः परिच्युतौ Very nice. आरभे महि च धारणाधिकम् आश्रिताः पुनरतः परिच्युतौ आरभे महि च धारणाधिकम् Very nice. Very nice. 2 lines together. तत्समस्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक आश्रिताः पुनरतः परिच्युतौ आरभे महि च धारणाधिकम् Very nice. Next. Purnachandra ji, you tell the 7th one. 7th one, ma'am. 7th one. तत्समास्वदनरूपिणीं स्थितिं त्वत्समास्वधिमयि विश्वनायक त्वत्समाधिमयि विश्वनायक. Mark those small lines in between. Tvat samadhi mayi vishwanayaka. Okay, ma'am. तत्समास्वधनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक आश्रिताः पुनरतः परिच्युतौ आरभे महि च धारणाधिकम्. One more time we'll have to do. Ashrita. Okay. You need not say ashritaha. It will not fall in place. Ashrita, a small f sound. Okay. Between these two. So ashrita, punarata. Whenever you have a pa, okay, pa after the visarga, you will have the small sound of f. Okay. It is called upadhmaniya. That small sound of f will be there. So ashrita punaratah parichyutau arabhe mahi cha dharanadhikam. Tell me. आश्रितः पुनरतः परिच्युतौ आरभे महि च धारणाधिकम्. I repeat again, ma'am. Yeah, sure. तत्समास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक आश्रितः पुनरतः परिच्युतौ आरभे महि च धारणाधिकम्. Very nice. Next, Deepti ji. Can Yes, you repeat? Yeah. Same, 7th one? No, 8th one will do. You repeat after me. Okay. Okay. Ithamabhyasana nirbharo lasat. इत्थमभ्यसन निर्भरोल्लसत् इत्थमभ्यसन Each and every निर्भरोल्लसत् word. Be very careful. No need to go fast. Go slow. Okay. Ithamabhyasana nirbharolasat. इत्थमभ्यसन निर्भरोल्लसत् Very nice. One more time. इत्थमभ्यसन निर्भरोल्लसत् Very nice. त्वत्परात्मसुखकल्पितोत्सवाः. त्वत्परात्मसुखकल्पितोत्सवाः त्वत्परात्मसुखकल्पितोत्सवाः Very nice. मुक्तभक्तकुलमौलितां गताः. मुक्तभक्तकुलमौलितां गताः मुक्तभक्तकुलमौलितां
इत्थमभ्यसननिर्भरोल्लसत्त्वत्परात्मसुखकल्पितोत्सवाः गताः सञ्चरेम शुकनारदादिवत् सञ्चरेम सुखनारदादिवत् सञ्चरेम शुकनारदादिवत् वेरी नाइस इत्थमभ्यसननिर्भरोल्लसत् त्वत्परात्मसुखकल्पितोत्सवाः इत्थमभ्यसननिर्भरोल्लसत् त्वत्परात्मसुखकल्पितोत्सवाः वेरी नाइस इत्थमभ्यसननिर्भरोल्लसत् त्वत्परात्मसुखकल्पितोत्सवाः मुक्तभक्तकुलमौलितां गताः सञ्चरेम शुकनारदादिवत् मुक्तभक्तकुलमौलितां गताः सञ्चरेम शुकनारदादिवत् वेरी नाइस मुक्तभक्तकुलमौलितां गताः सञ्चरेम शुकनारदादिवत् वेरी नाइस टू लाइन्स टुगेदर इत्थमभ्यसननिर्भरोल्लसत् त्वत्परात्मसुखकल्पितोत्सवाः मुक्तभक्तकुलमौलितां गताः सञ्चरेम शुकनारदादिवत् वेरी नाइस नेक्स्ट हु इज द लक्ष्मी जी सरस्वती मैम हाँ सॉरी सरस्वती जी इत्थमभ्यसन निर्भरोल्लसत् त्वत्परात्मसुखकल्पितोत्सवाः मुक्तभक्तकुलमौलितां गताः सञ्चरेम शुकनारदादिवत् वेरी नाइस सरस्वती जी यू रिपीट द नेक्स्ट वन यस मैम ninth one right okay त्वत्समाधिविजयेतु यः पुनः त्वत्समाधिविजयेतु यमः पुनः येतु यः पुनः येतु यः पुनः very nice one more time तत्समाधिविजये it is not that twat yours twat Yes. त्वत्समाधिविजयेतु यः पुनः त्वत्समाधिविजयेतु यमः यः पुनः पुनः again पुनः Yes. त्वत्समाधिविजयेतु यः पुनः very nice मंक्षु मोक्षरसिकः क्रमेण वा मंचु मोक्ष मंक्षु मोक्षरसिकः क्रमेण वा मंक्षु मोक्षरसिक क्रमेण वा very nice मंचु मंचु here be careful it is not n it is not n it is ng okay so mankshu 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 moksharasika kramena va मंक्षु मोक्षरसिक क्रमेण वा yes one more time मंक्षु मोक्षरसिक क्रमेण वा very nice योगवश्यमनिलं षडाश्रय okay षडाश्रयैः
योगवश्यमनिलं षडाश्रयैः योगवश्यमनिलं षडाश्रयैः उन्नयत्यजसुषुम्नया शनैः उन्नयत्यज उन्नयत्यज सुषुम्नया शनैः सुषुम्नया ओके it's not easy. उन्नयत्यज सुषुम्नया शनैः सुषुम्नया हैः सुषुम्नया हैः शनैः means slowly. सुषुम्नया शनैः सुषुम्नया शनैः उन्नयत्यज सुषुम्न Shushumnaya. If you remember in Lalita Sahasranamam also we had done this. Shushumna Nadi and all these things are there. You would have you remember those? So that is what they are saying here. Okay. Shushumnaya Shanaihi, slowly rising. Yes, ma'am. Unnayatyaja Shushumnaya Shanaihi. उन्नयत्यज सुषुम्नया शनैः Very nice. One more time. उन्नयत्यज सुषुम्नया शनैः First line will do. Tvatsamadhi vijayetu yaf punaha Mangshu moksharasika kramena va. त्वत्समाधिविजये तु यः पुनः मङ्क्षु मोक्षरसिकः क्रमेण वा त्वत्समाधिविजये तु यः पुनः मङ्गुमोक्षरसिकः क्रमेण वा मङ्गुमोक्षरसिकः क्रमेण वा योगवश्यमनिलं षडाश्रयैः उन्नयत्यज सुषुम्नया शनैः योगवश्यमनिलं षडाश्रयैः योगवश्यमनिलं षडाश्रयैः उन्नयत्यज सुम्नया शनैः सुम्नया शनैः सुषुम्नया शनैः Very nice. One more time. योगवश्यमनिलं षडाश्रयैः उन्नयत्यज सुषुम्नया शनैः Very nice. Two lines together. तत्स्वमादिविजये तु यः तत्समाधिविजये तु यः त्वत्समाधिविजये तु यः पुनः मङ्क्षुमोक्षरसिकः क्रमेण वा योगवश्यमनिलं षडाश्रयैः उन्नयत्यज
त्यज शुषुम्नयाः शनैः. Very nice. Few more time practice, you will get it. Lakshmi ji, ninth one. वत् Ninth one. वत्समाधिविजये दुयः पुनः Start again. मांसु मैम Start again. त्वत्समाधिविजये दुयः पुनः मंशु मोक्षरसिह क्रमेण वा योगवस्य मणिलं सदाश्रयैः उन्नयत्यजस् सुषुम्नयासनैः. Very nice. Next, Anita ji, repeat. Yes, ma'am. लिङ्गदेहमपि सन्त्यजन्नथो लिङ्गदेहमपि सन्त्यजन्नतो लिङ्गदेहमपि सन्त्यजन्नथो Very nice. लीयते त्वयि परे निराग्रहः लीयते त्वयि परे निराग्रहः लीयते त्वयि परे निराग्रयः ग्रह. Here is not there. निराग्रहः. Very nice. One more time. लीयते त्वयि परे निराग्रहः. ऊर्ध्वलोककुतुकीतुमूर्धतः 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 सार्धमेव करणैर्निरीयते सार्धमेव करणैर्निरीयते सार्धमेव करणैर्निरीयते. Very nice. लिङ्गदेहमपि सन्त्यजन्नथो लीयते त्वयि परे निराग्रहः लिङ्गदेहमपि सन्त्यजन्नथो लीयते त्वयि परे निराग्रहः लिङ्गदेहमपि सन्त्यजन्नथो लीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुतुकीतुमूर्धतः सार्धमेव करणैर्निरीयते ऊर्ध्वलोककुतुकीतुमूर्धतः सार्धमेव करणैर्निरीयते ऊर्ध्वलोककुतुकीतुमूर्धतः सार्धमेव करणैर्निरीयते. Very nice. 2 lines together. 4 lines together, na? Both the lines together. Lingadeham from there. लिङ्गदेहमपि सन्त्यजन्नथो लीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुतुकीतुमूर्धतः सार्धमेव करणैर्निरीयते. Very nice. Kamalaji. Yes, ma'am. लिङ्गदेहमपि सन्त्यजन्नतो लीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुतुकीतुमूर्धतः सार्धमेव करणैर्निरीयते. Very nice. 5 more are there. Okay. We'll do 2 more and then we'll do the practice. Okay. Next, who is there, ma? Purna Chandra ji. Yes, ma'am. Okay, 11th one. अग्निवासरवलक्षपक्षगैः
अग्निवासर अग्निवासरवर वलर वासरव लक्ष्य पक्षगैः tell it slowly only, it is little difficult to pronounce. अग्निवासरव लक्ष्य पक्षगैः हाँ अग्निवासरव लक्ष्य पक्षगैः very nice. उत्तरायण जुषा च देवतैः दैवतैः उत्तरायण जुषा च दैवतैः उत्तरायण जुषा च दैवतैः उत्तरायण जुषा च दैवतैः प्रापितोरविपदं भवत्परः और भवत्परो anything is okay. प्रापितोरविपदं भवत्परो प्रापितोरविपदं भवत्परो प्रापितोरविपदं भवत्परो मोदवान् ध्रुवपदान्तमीयते मोदवान् ध्रुवपदान्तमीयते मोदवान् ध्रुवपदान्तमीयते अग्निवासरवलक्षपक्षगैः उत्तरायणजुषा च दैवतैः अग्निवासरव लक्ष्य पक्षगैः उत्तरायण जुषा च दैवतैः अग्निवासरव लक्ष्य पक्षगैः उत्तरायण जुषा च दैवतैः वेरी नाइस प्रापितोरविपदं भवत्परो मोदवान् ध्रुवपदान्तमीयते प्रापितोरविपदं भवत्परो मोदवान् ध्रुवपदान्तमीयते प्रापितोरविपदं भवत्परो मोदवान् ध्रुवपदान्तमीयते वेरी नाइस टू लाइन्स टुगेदर अग्निवासरव लक्ष्यपक्षगैः उत्तरायणजुषा च दैवतैः प्रापितोरविपदं भवत्परो मोदवान् ध्रुवपदान्तमीयते वेरी नाइस மேடம் எந்த இது சாப்டர் மேடம்? நான் லேட் ஜாயினிங். ரொம்ப லேட். ஓகே फोर्थ நான் இப்பதான் फोर्थ மேடம் फोर्थ दशकम ஓகே you are doing the 11th one. नेक्स्ट यारम्मा आफ्टर पूर्णचंद्र जी दीप्ति जी अग्निवासरवलक्षपक्षगैः उत्तरायणजुषा च दैवतैः प्रापितोरविपदं भवत्परो मोदवान् ध्रुवपदान्तमीयते. very nice just one moment just hold on I'll just come back. Okay we'll do the 12th one. Next is who was telling? I am only Deepti. हाँ दीप्ति जी ओके 12th आस्थितोऽथ महरालये यदा आस्थितोऽथ महरालये यदा very nice one more time. आस्थितोऽथ महरालये यदा आस्थितोऽथ महरालये यदा
शेषवक्त्रदहनोष्मणार्ध्यते शेषवक्त्रदहनोष्मणाद्यते शेषवक्त्रदहनोष्मणार्ध्यते ईयते भवदुपाश्रयास्तदा ईयते भवदुपाश्रयस्तदा ईयते भवदुपाश्रयैस्तदा उपाश्रयस्तदा ईयते भवदुपाश्रयस्तदा ईयते भवदुपाश्रयस्तदा वेधसः पदमतः पुरैव वा वेधसः पदमतः पुरैव वा पुरैव वा वेधसः पदमतः पुरैव वा पुरैव वा वेधसः पदमतः पुरैव वा वेधसः पदमतः पुरैव वा पुरैव वा वेधसः पदमतः पुरैव वा आस्थितोऽथ महरालये यदा शेषवक्त्रदहनोष्मणार्ध्यते आस्थितोऽथ आस्थितोऽथ महरालये यदा शेषवक्त्रदहनोष्मणार्ध्यते आस्थितोऽथ महरालये यदा शेषवक्त्रदहनोष्मणार्ध्यते ईयते भवदुपाश्रयस्तदा वेधसः पदमतः पुरैव वा ईयते भवदुपाश्रयस्तदा वेधसः पदमतः पुरैव वा ईयते भवदुपाश्रयस्तदा वेधसः पदमतः पुरैव वा nice बोधनम् ओके आस्थितोऽथ आस्थितोऽथ महरालये यदा शेषवक्त्रदहनोष्मणार्ध्यते ईयते भवदुपाश्रयस्तदा वेधसः पदमतः पुरैव वा very nice next who is that Saraswati ji आस्थितोद महरालये यदा शेषवक्त्रदहनोष्मणाद्यते ईयते भवदुपाश्रयस्तदा वेधसः पदमतः पुरैव वा that's it very nice மேடம் நான் படிக்கலாமா பிரேமாமணி wait just okay Prema ji you can do the next one I'll finish off today we already are lagging behind okay Prema ji you repeat the 13th one okay ஓகே மேடம் तत्र वा तव पदेऽथवा वसन् तत्र वा तव पदेऽथवा वसन् तत्र वा तव पदेऽथवा वसन् प्राकृत प्रलय एति मुक्तदाम् प्राकृत प्रलय एति मुक्तताम् प्राकृत प्रलय एति मुक्तताम् it is if it is written as one make it as tam okay tam swech yeah
स्वेच्छया खलु पुरा विमुच्यते स्वेच्छया खलु पुरा विमुच्यते स्वेच्छया खलु पुरा विमुच्यते संविभिद्य जगदण्डमोजसा संविभिद्य जगद संविभिद्य जगदण्डमोजसा संविभिद्य जगदण्डमोजसा. Very nice. First line. तत्र वा तव पदे तवा वसन् प्राकृत प्रलय एति मुक्तताम्. तत्र वा तव पदे तवा वसन् प्राकृत प्रलय एति मुक्तताम्. तत्र वा तव पदे तवा वसन् प्राकृत प्रलय एति मुक्तताम्. स्वेच्छया खलु पुरा विमुच्यते संविभिद्य जगदण्डमोजसा. स्वेच्छया खलु पुरा विमुच्यते संविभिद्य जगदण्डमोजसा. स्वेच्छया खलु पुरा विमुच्यते संविभिद्य जगदण्डमोजसा. Very nice. Two lines together. तत्र वा तव पदे तवा वसन् प्राकृत प्रलय एति मुक्तताम्. स्वेच्छया खलु पुरा विमुच्यते संविभिद्य जगदण्डमोजसा. Very nice. तत्र एक बार No, one time. Okay. Lakshmi ji. Yes, ma'am. तत्र वा तव पदे तवा वसन् प्राकृत प्रलययेति मुक्तदाम्. स्वेच्छया खलु पुरा विमुच्यते संविभिद्य जगदण्डमोजसा. Very nice. Next. Next, who is there? Anita ji. Yes, ma'am. 14th one. तस्य च क्षितिपयो महो निलत्. तस्य च क्षितिपयो महो निलत्. तस्य च क्षितिपयो महो निलत्. Nilad it till it you can निलत्. say. Okay. तस्य च क्षितिपयो महो निलत्. यो महत् प्रकृति सप्तकावृतिः. यो महत् प्रकृति सप्तकावृतिः. यो महत् प्रकृति सप्तकावृतिः. Very nice. Should I repeat, ma'am? हाँ. तस्य च क्षितिपयो महो निलत्. यो महत् प्रकृति सप्तकावृतिः. तत्तदात्मकतया विशन् सुखी. तदात्मकतया विशन् सुखी. Very nice. तदात्मकतया विशन् सुखी. याति ते पदमनावृतं विभो. याति ते पदमनावृतं विभो. याति ते पदमनावृतं विभो. Very nice. First line.
तस्य च क्षितिपयो महो निलद् यो महत् प्रकृतिसप्तकावृतिः तस्य च क्षितिपयो महो निल यो महत् प्रकृतिसप्तकावृतिः One more time. तस्य च क्षितिपयो महो निल यो महत् प्रकृतिसप्तकावृतिः तत्तदात्मकतया विशन् सुखी याति ते पदमनावृतं विभो तत्तदात्मकतया विशन् सुखी याति ते पदमनावृतं विभो Very nice. तस्य च क्षितिपयो महो निल यो महत् प्रकृतिसप्तकावृतिः तत्तदात्मकतया विशन् सुखी याति ते पदमनावृतं विभो Very nice. Next. Kamalaji. तस्य च क्षितिपयो महो निलद् यो महत् प्रकृतिसप्तकावृतिः तत्तदात्मकतया विशन् सुखी याति ते पदमनावृतं विभो Very nice. Repeat Madam, the- one doubt, madam. हाँ. Saptakavriti, yeah, saptakavritihi, yeah. वृत्ति ई Vritihi. Okay. दीर्घ हाँ ओके पूर्णचंद्रा जी रिपीट द 15th one. Yes, ma'am. हाँ अर्चिरादिगतिमीदृशीं व्रजन् अर्चिरादिगतिमीदृशीं व्रजन् अर्चिरादिगतिमीदृशीं व्रजन् वेरी नाइस विच्युतिं न भजते जगत्पते विच्युतिं न भजते जगत्पते विच्युतिं न जगते न भजते जगत्पते जगत्पते विच्युतिं न भजते जगत्पते विच्युतिं न भजते जगत्पते वेरी नाइस सच्चिदात्मक भवद्गुणोदयान् सच्चिदात्मक भवद्गुणोदयान् One more time. सच्चिदात्मक भवद्गुणोदया दयान् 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 हाँ Okay. दयान् हाँ सच्चिदात् हाँ सॉरी टेल सच्चिदात्मक भवद्गुणोदयान् उच्चरन्तमनिलेश पाहि माम् उच्चरन्तमनिलेश पाहि माम् उच्चरन्तमनिलेश पाहि माम् वेरी नाइस अर्चिरादिगतिमीदृशीं व्रजन् विच्युतिं न भजते जगत्पते अच्छिरादिगतिमीदृशीं व्रजन् विच्युतिं न भजते जगत्पते अच्छिरादिगतिमीदृशीं व्रजन् विच्युतिं न भजते जगत्पते सच्चिदात्मक भवद्गुणोदयान् उच्चरन्तमनिलेश पाहि माम् सच्चिदात्मक भवद्गुणोदयान् उच्चरन्तमनिलेश पाहि माम् सच्चिदात्मक भवद्गुणोदयान् दयान् उच्चरन्तमनिलेश पाहि माम् 2 lines together अच्छिरादिगतिमीदृशीं व्रजन्
च्युतिं न भजते जगत्पते सच्चिदात्मक भवद्गुणोदयान् उच्चरन्तमनिलेश पाहि माम्. Very nice. Deepti ji. Yes. अर्चिरादिगतिमितृषिं व्रजन् विच्युतिं न भजते जगत्पते सच्चिदात्मक भवद्गुणोदयान् उच्चरन्तमनिलेश पाहि माम्. Very nice. So all the 15. So this Dashakam has got 15 shlokas, unlike the others which had only 10. So here we have 15. Okay. Right. We'll complete the class. We'll finish the class. नमामि नारायणपादपङ्कजं करोमि नारायणपूजनं सदा वदामि नारायणनामनिर्मलं स्मरामि नारायणतत्त्वमव्ययं नारायण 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 नारायण. श्री कृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव. श्री कृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव. श्री कृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव. सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्. ॐ शान्ति शान्ति शान्तिः. हरिः ॐ श्री गुरुभ्यो नमः. हरिः ॐ. हरि ओम तत्सत्. We'll meet in the next class. हरि ओम. Now later message.